यद्भूतं यच भाव्यं स नो जदन्नेनातिरोहति एतः वानस महिमातो जायं सपूर्वकः पादोऽस्य विश्वा त्रिपादस्यामृतं दवि त्रिपादूर्ध्व उदयपुरुषः पादोऽस्येह भवत् पुनः ततो रामशासनानसने अभि ततो विराड जायत विराजो अधिपूरुषः स जातो अत्यरिचत भूमिमथो पुरः तस्माज्जज्ञात् सामानि जज्ञरे छन्दागुंसि जज्ञरे तस्माद् जायत तस्मादस्व यन्त जेके चोभयादतः गावो ह जज्ञरे तस्मादाता अजामयः जगम्बरहि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या सदेजत्पुरुषं व्यददुः कतिधा व्यकल्पयं नामुखं किमस्यासीत् किं बाहु रोहपादा उचेते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातसक्षोः सूरजो अजायत वायुसप्राणसमुखादग्निरजायत नाभ्या आसीदन्तरिक्षग्वं शीर्ष्णाद्याः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रा तथा लोकाकल्पयां नाजत्पुरुषेण हविका जज्ञमतन्वत वसन्तोऽस्यासीदाजं ग्रीष्म इद्मः शरद्धभिः सप्ताशासनपरिधयस्त्रिः सप्तसमिदः कृताः देवाः जज्ञन्तनबाण अपनन् पुरुषं पशुं महजज्ञेन जज्ञमयजं तदेवास्तानि निप्रथमान्यासन्नातेह नाकं महिमानः सचन्त्रजत्र पूरवे साध्या शन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसा स विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधूपमेति तनमर्तस्य देवत्व जानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवरणं तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति।